शय्यामूले समागच्छति निजसल्लापमाधुर्ये विनिरुच्यते यच्चञ्जीरे पण्डितश्रीपदाम्बुज वरालीवन्दगमन महालावण्यसेवि सम्पत्करी समारूढे सिन्दूरविरसेवितायै नमः अस्माकमर्चितायै नमः विद्यापराक्रमारोपे नैरित्सन महावासनत्यक्तायै नमः कामेश्वरसिद्धायै नमः शमण्डासुरञ्जगायै नमः ब्रह्मोपेन्द्रमहेन्द्रादि देवसुन्दरवैवृन्दिविवेदिन्यै नमः मणिपूरान्तरुदितायै नमः विष्णुवृन्दविवेदिन्यै नमः कुण्डलिन्यै नमः विसदन्तरणीयस्यै नमः भावनायै नमः भावनागव्यायै नमः भवारण्यकुटारिकायै नमः पत्रप्रयायै नमः शाम्भव्यै नमः शारदाराध्यायै नमः शर्वायै नमः शर्व नमः निर्लेपायै नमः निराकाराय नमः निर्गुणाय नमः क्रोधजमन्यै नमः निर्लोभाय नमः लोभनाशन्यै नमः निस्संशयाय नमः संशयज्ञै नमः भवायै नमः भवज्ञाय नमः निर्विकल्पाय निर्व्याधाय नमः निर्वेदाय नमः निर्नाशाय नमः निर्भयन्यै श्रीबलाम्जे हेमावां गणेवाभ्यां लाभ्यमाना।